महाभारतं विश्वरूपप्रदर्शनम्। परशुरामस्य उपदेशस्य अनन्तरं पण्वः उक्तवान्, दुर्योधन, सन्धेः अङ्गीकारः सर्वदृष्ट्या अपि हितकरः। तेनैव भवतः शक्तिः वर्धिष्यते। समस्तं भूमण्डलं शासनीयं चेत् पाण्डवानां साहाय्यम् अनिवार्यम्। अहम् एकः एव महाशक्तिशाली इति भवान् यत् चिन्तयति तत् सर्वथा मिथ्या। एतत् स्पष्टतया अवगन्तुम् अहम् मातलेः कथां श्रावयामि। मातलिः देवेन्द्रस्य सारथिः। मातलेः पुत्री गुणकेशी अपूर्वसुन्दरी। तस्याः सौन्दर्यस्य अनुगुणः वरः भूलोके देवलोके वा कोऽपि न प्राप्तः। अतः योग्यस्य वरस्य अन्वेषणार्थं मातलिः नागलोकं प्रति प्रस्थितवान्। मध्ये मार्गं नारदः मिलितः। त्रयः अपि सम्भूय नागलोकं गतवन्तः। वरुणः तान् आदरेण सत्कृतवान्। तेषाम् आगमनकारणं ज्ञात्वा नागलोके भ्रमणार्थम् अनुज्ञां दत्तवान् च। बहुधा अटनानन्तरं भोगवतीपुरे सुन्दरः योग्यः वरः मातलिना दृष्टः। तस्य नाम सुमुखः इति। एषः गुणकेश्याः अनुरूपः वरः। अतः सः एतं विवाहप्रस्तावं यथा अङ्गीकुर्यात् तथा करोतु कृपया इति नारदं सानुरोधं प्रार्थितवान् मातलिः। नारदः सुमुखस्य पितामहस्य आर्यकस्य समीपं मातलिं नीत्वा परिचयं कारितवान्। तदीयाम् अपेक्षां प्रकटितवान् च। आर्यकः एतं प्रस्तावं श्रुत्वा सन्तुष्टः। तथापि सः स्वस्य असहायकतां प्रदर्शयन् उक्तवान्, ऋषिवर, सद्यः काले गरुणेन मम पुत्रः संहृतः। मासाभ्यन्तरे पौत्रं सुमुखम् अपि खादिष्यामि इति भयवचनम् उक्त्वा गतः अस्ति सः। एतस्मात् वयं सर्वे भीताः स्मः। एतादृशे काले विवाहः कथं वा अङ्गीकर्तुं शक्येत इति। एतत् श्रुत्वा मातलिः क्षणकालं विचिन्त्य अवदत्, महाशय, भवान् पौत्रं सुमुखम् आवाभ्यां सह इन्द्रलोकं प्रेषयतु। वयं कमपि उपायं कृत्वा सुमुखस्य रक्षणं चिन्तयिष्यामः इति। आर्यकः मातलेः प्रस्तावम् अङ्गीकृतवान्। मातलिः नारदः च सुमुखेन सह देवेन्द्रसमीपं गतवन्तौ। तत्समये विष्णुः देवेन्द्रेण सह वार्तालापं कुर्वन् आसीत्। मातलिः स्वस्य समस्यां निवेदितवान्। तत् श्रुत्वा विष्णुः उक्तवान्, सुमुखाय अमृतं दत्त्वा तमपि अमरं करोतु। एतेन समस्या परिहृता भविष्यति इति। एवं कृतं चेत् गरुडः क्रुद्धः भवेत् इति चिन्तितवान् इन्द्रः विष्णुम् अवदत्, भवान् एव स्वहस्तेन सुमुखाय अमृतं ददातु कृपया इति। तदा विष्णुः, देवेन्द्र, भवान् अस्ति सर्वलोकानाम् अधिपतिः। कस्मात् भयं भवतः? निर्भयः सन् एतत् कार्यं समापयतु भवान् इति उक्तवान्। देवेन्द्रः सुमुखाय अमृतं न दत्तवान्, किन्तु सुमुखं तु दीर्घायुष्मन्तं कृतवान्। एतस्मात् मरणभीतिः तु अपगता। अतः सुमुख गुणकेश्योः विवाहः सम्पन्नः। पत्न्याः सह सुखेन वासम् आरब्धवान् सुमुखः। सुमुखस्य दीर्घायुष्मत्वं विवाहवार्तां च श्रुत्वा गरुडः नितरां क्रुद्धः जातः। सः इन्द्रसमीपं गत्वा अवदत्, भवान् मम आहारम् अपहृत्य मम अपमाननं कृतवान्।
मम शक्तिं जानन् अपि भवान् एतद्दुस्साहसं कर्तुम् उद्युक्तः अस्ति। मम अनुमतिं विना सुमुखः दीर्घायुष्मान् कृतः भवान्, एषः अक्षम्य अपराधः। अतः अहं भवन्तं दण्डयिष्यामि एव इति। गरुडस्य एतां गर्वोक्तिं श्रुत्वा असन्तुष्टः विष्णुः मम उपस्थितौ एव एतादृशं गर्ववचनं वदतः भवतः कियद्धार्ष्ट्रियम्। भवता मम वाहनत्वं प्राप्तं यत् तदेव एतस्य गर्वस्य कारणं स्यात्। किन्तु मां वोढुं सामर्थ्यं भवतः यदि स्यात् तर्हि क्षणकालं मम वामहस्तस्य भारं वहतु तावत्। इति उक्त्वा स्वस्य वामहस्तं गरुडस्य पृष्ठभागे स्थापितवान्। किन्तु गरुडः तं भारं वोढुं सर्वथा असमर्थः सन् भूमौ पतितवान्। गरुडस्य अहङ्कारः भग्नः। सः विष्णुं नमस्कृत्य क्षमायाचनं कृत्वा प्राणदानकृपां प्रार्थितवान्। एवं गरुडगर्वभङ्गकथां दुर्योधनं श्रावयित्वा कण्वः उक्तवान्, दुर्योधन, पाण्डवैः सह युद्धं यदि क्रियते तर्हि भवतः अपि गतिः गरुडस्य इव एव भवेत्। अद्य भवतः रक्षणार्थं श्रीकृष्णः स्वयं भवद्वारदेशे उपस्थितः अस्ति। अतः तस्य वचनम् अङ्गीकृत्य स्वस्य कुलस्य च सर्वनाशं निवारयतु कृपया इति। दुर्योधनः उपहासमिश्रितहासं दर्शयन् कर्णं दृष्ट्वा कण्वं पुनः अवदत्, किं करणीयं, किं न करणीयम् इति अहं सम्यक् जानामि। तद्विषये कस्यापि उपदेशस्य आवश्यकता नास्ति मम इति। एतदनन्तरं नारदः दुर्योधनम् उक्तवान्, दुर्योधन, अनुक्तग्राहितां परित्यज्य ज्येष्ठानां वचनं शृणोतु कृपया। पूर्वं गालवः नाम कश्चन विश्वामित्रशिष्यः आसीत्। सः अपि भवान् इव अनुक्तग्राही एव आसीत्। तस्य कथां श्रावयामि। गालवः विद्याभ्यासानन्तरं गुरवे गुरुदक्षिणां दातुम् इष्टवान्, किन्तु विश्वामित्रः गुरुदक्षिणास्वीकारं निराकृतवान्। मया गुरुदक्षिणा दातव्या एव इति गालवः पुनः पुनः उक्तवान्। तदा अप्रसन्नः विश्वामित्रः, यदि गुरुदक्षिणा दातव्या एव इति भवान् चिन्तयति तर्हि 800 श्वेताश्वान् आनीय ददातु। तेषां सर्वेषाम् एकः कर्णः कृष्णवर्णीयः स्यात् इति उक्तवान्। गालवः गुरोः एतादृशीं विलक्षणाम् अपेक्षां श्रुत्वा दिग्भ्रान्तः। तादृशाः अश्वाः कुत्र लभ्यन्ते इति न जानाति स्म सः। तान् क्रेतुं धनम् अपि न आसीत् तत्समीपे। अतः सः विष्णुं ध्यातवान्। अनन्तरक्षणे तस्य पुरतः गरुडः प्रत्यक्षः जातः। सः गालवम् अवदत्, भवतः साहाय्यार्थं भगवान् विष्णुः मां प्रेषितवान् अस्ति। गालवः यत्र वदति तत्र नेतव्यः इति माम् आदिष्टवान् अपि अस्ति सः इति। सन्तुष्टः गालवः गरुडस्य पृष्ठभागे उपविश्य पूर्वस्यां दिशि गच्छतु तावत् इति आदिष्टवान्। गरुडः वेगेन ततः प्रस्थितवान्। एवं तीव्रवेगेन भवान् गच्छति चेत् मया किमपि स्पष्टतया न दृश्यते। अतः गमनं मन्दीकरोतु कृपया। मया विशिष्टलक्षणोपेताः अश्वाः अन्वेष्टव्याः सन्ति इति असूचयत् गालवः। गरुडः गालवस्य समस्यायाः परिहारार्थं मार्गम् एवं सूचितवान्। अश्वाः क्रयणात् एव प्राप्यन्ते। अश्वक्रयणार्थं भवते धनम् अत्यावश्यकम्। अतः यदि भवतः अनुज्ञा स्यात् तर्हि अहं भवन्तं प्रतिष्ठानपुराधीशस्य ययातेः समीपं नयेयम्। तं धनं प्रार्थयितुम् अर्हति भवान् इति। गालवः एतत् अङ्गीकृतवान्।
ततः गरुडः तं ययाति समीपं नीतवान्। ययातिः गालवस्य अपेक्षां श्रुत्वा अवदत्, मित्र, इदानीं मम धनागारं रिक्तम्। अतः भवते धनं दातुं न शक्नोमि, किन्तु मम पुत्रीं माधवीं भवते दातुं शक्नोमि। तस्याः साहाय्येन भवान् अश्वान् प्राप्नोतु इति। गालवः माधव्याः स्वीकारं यदा अङ्गीकृतवान् तदा गरुडः, भवान् इदानीं माधव्याः साहाय्येन अश्वान् प्राप्तुं प्रयत्नं कर्तुम् अर्हति खलु, अतः अहं प्रतिगच्छामि इति उक्तवान्। गालवस्य अनुज्ञां प्राप्य प्रतिगतवान् च गालवः माधव्याः सह अयोध्याधिपतेः समीपं गतवान्। अयोध्याधिपतिः गालवस्य कथां श्रुत्वा, एषः माधवी मम अन्तःपुरे भवति चेत् प्रतिफलरूपेण अहं भवते 1,000 अश्वान् दद्याम्। किन्तु भवत्सूचितलक्षणोपेताः अश्वाः मत्काशे 200 संख्याकाः एव सन्ति। तान् नेतुम् अर्हति भवान् इति अकथयत्। माधव्याम् एकं पुत्रं प्राप्य अयोध्याधिपतिः तां गालवाय प्रत्यर्पितवान्। एतदनन्तरं काशीनरेशस्य दिवोदासस्य समीपं गतवान् गालवः। काशीनरेशस्य समीपे एव कृष्णकर्णयुक्ताः श्वेताश्वाः 200 संख्याकाः एव आसन्। दिवोदासः माधवीं प्राप्य तान् 200 अश्वान् गालवाय दत्तवान्। एकं पुत्रं प्राप्य सः अपि माधवीं प्रत्यर्पितवान्। एवम् एव भोजनगरस्य राज्ञे अशीनराय अपि माधवीं दत्त्वा 200 अश्वान् प्राप्तवान् गालवः। एतावता तेन 600 अश्वाः सम्पादिताः आसन्। पुनः 200 अश्वाः कथं प्राप्तव्याः इति न ज्ञातवान् गालवः। अत्रान्तरे गरुडः पुनः मिलितः। पुनरपि 200 अश्वाः भवता प्राप्तुं न शक्याः, यतः तादृशाः अश्वाः लोके अन्ये न सन्ति एव। अतः एतावता प्राप्तवान् 600 अश्वान् माधवीं च विश्वामित्राय अर्पयतु इति सूचितवान् सः। गालवः तथैव कृतवान्। एवं गालवकथां दुर्योधनं श्रावयित्वा अवदत् नारदः, महान्तं परिश्रमं कृत्वापि गालवः अन्ततो गत्वा पराजयम् अङ्गीकृतवान्। भवता अपि तथैव करणीयं भवेत्। अतः हितैषिणां वचनस्य पालनम् एव एतदवसरे श्रेयसे इति। कस्यापि उपदेशस्य प्रभावः यदा दुर्योधने न अभवत् तदा धृतराष्ट्रः श्रीकृष्णम् अवदत्, कृष्ण, यत् प्रवर्तमानम् अस्ति तत् मम सम्मतं सर्वथा न, किन्तु पराधीनः अहं किं वा करवाणि? दुर्योधनस्य विवेकबोधनं मया न शक्यते। भवान् एव पुनरपि प्रयत्नं करोतु इति। तदा श्रीकृष्णः दुर्योधनं सम्बोधयन् अवदत्, भवादृशेन जनेन तादृशः व्यवहारः न करणीयः, यश्च दुष्टैः जनैः क्रियते। किम् उचितं, किम् अनुचितम् इति भवान् जानाति एव। पाण्डवानां पराक्रमः भवता अनवगतः तु सर्वथा न। तैः सह सन्तोषेण भवतां वासः सर्वेषां प्रियः स्यात् इति। भीष्मः द्रोणः चापि श्रीकृष्णस्य कथनं समर्थितवन्तौ। विदुरः अपि दुर्योधनम् अवदत्, अहं भवतः विषये अधिकचिन्तनं न करोमि। भवतः मातापित्रोः गान्धारी धृतराष्ट्रयोः हितविषये मम विशेषास्था। भवते जन्म दत्तवन्तौ तौ इदानीम् अनाथौ जातौ इति। धृतराष्ट्रः दुर्योधनं हितं बोधयितुं पुनः एकवारं प्रयत्नम् अकरोत्। कृष्णस्य मैत्री सर्वविधदृष्ट्या अपि अस्माकं हिताय एव। एतादृशस्य अवसरस्य त्यागः विवेकिनां लक्षणं न इति।
दुर्योधनः कस्यापि हितवचनम् अङ्गीकर्तुं सिद्धः न आसीत्। सः कृष्णं सम्बोधयन् अवदत्, कृष्ण, सर्वे मयि एव दोषम् आरोपयन्तः सन्ति। भवान् अपि पाण्डवानां पक्षम् एव समर्थयति। तेषां प्रतिनिधित्वेन एव भवान् अत्र उपस्थितः अस्ति अपि। सर्वे माम् एव दोषकर्तारं वदन्ति खलु। मया तादृशः को वा दोषः कृतः? पाण्डवाः स्वेच्छया एव द्यूते प्रवृत्ताः। अस्मान् विरुध्य किमर्थं युद्धसन्नाहं कुर्वन्तः सन्ति ते? यदा शत्रुः युद्धसन्नाहं करोति तदा को वा क्षत्रियः मौनम् उपविशेत्? अहं देवेन्द्रात् अपि भीतः न भवामि। एवं स्थिते मानवराजेभ्यः कुतो वा भीतिः भवेयम्? यदा अहं राजनीतिज्ञः न आसम् तदा पाण्डवेभ्यः राज्यं दत्तम् आसीत्। अनन्तरकाले ते स्वस्य अविवेकेन एव तत् मह्यम् अर्पितवन्तः। यावत् अहं जीवामि तावत् अर्धराज्यं किम् सूच्यग्रमितां भूमिम् अपि पाण्डवेभ्यः न दास्यामि। अतः एतद्विषये इतः परं चर्चा उपदेशः वा मास्तु सर्वथा इति। श्रीकृष्णः अन्तिमतया जागरूकतावचनं वदन् अवदत्, यः स्वस्य मृत्युं स्वयम् आलिङ्गितुं प्रवर्तते तं को वा निवारयेत्? पाण्डवानां विषये भवता यद्यत् अन्याय्यं कृतं तत् सर्वं लोकविदितम् एव। भवता कृतानि कुतन्त्राणि अपि अनल्पानि। एवं स्थिते अपि भवान् वदति, मया किमपि पापं न कृतम् एव इति। भवतः हितार्थम् उच्यमानं किमपि न रोचते भवते। अग्रे समग्रं राज्यम् एव ते भवतः यदा बलात् वशीकरिष्यन्ति तदा भवता विवेकः प्राप्येत इति। एतत् श्रुत्वा नितरां क्रुद्धः दुर्योधनः आसनात् उत्थाय सभातः निर्गतवान्। तत्पक्षसमर्थकाः राजानः तम् अनुसृतवन्तः। तदा श्रीकृष्णः धृतराष्ट्रम् उक्तवान्, महाराज, यदि सर्वनाशः निवारणीयः तर्हि दुर्योधनं तदनुयायिनः च बद्ध्वा पाण्डवाधीनान् करोतु, सन्धिप्रस्तावं च उपस्थापयतु इति। श्रीकृष्णस्य एतत् वचनं श्रुत्वा भीतः धृतराष्ट्रः गान्धारीद्वारा दुर्योधनाय वार्तां प्रेषितवान् यत् सन्धिप्रस्तावः अङ्गीकरणीयः इति। किन्तु दुर्योधनस्य निर्णये किमपि परिवर्तनं न जातम्। दुर्योधनं तत्पक्षसमर्थकान् च बद्ध्वा पाण्डवाधीनान् करोतु इति धृतराष्ट्रं सूचितवान् अस्ति श्रीकृष्णः इति वार्ता यदा ज्ञाता तदा दुःशासनः दुर्योधनम् अवदत्, अग्रज, वयम् एव कुतः कृष्णं न बध्नीयाम? कृष्णः बद्धः चेत् पाण्डवाः दन्तरहिताः सर्पाः इव शक्तिहीनाः स्युः एव इति। सात्यकिः दुर्योधनादीनाम् एतत् कुतन्त्रं ज्ञातवान्। राजसभां प्रविश्य सः कृष्णं विषयं निवेदितवान्। धृतराष्ट्रः सर्वे सभासदः चापि निवेदिताः तेन। तदा धृतराष्ट्रः झटिति वार्तां सम्प्रेष्य दुर्योधनं राजसभां प्रति आनायितवान्। तेन अकृत्यं यत् चिन्तितं तदर्थं तं सम्यक् भर्त्सितवान् च। विदुरः अपि पूर्णायां तस्यां सभायां दुर्योधनं भर्त्सितवान्। तदा श्रीकृष्णः दुर्योधनम् उद्दिश्य अवदत्, भोः, किं माम् एकाकिनीं भावयति भवान्? अहं कदापि न एकाकी। मयि एव प्रपञ्चस्य समग्रा सेनाशक्तिः निहिता अस्ति। तावदेव न, अन्धकवृष्ण्यादयः योद्धारः, पाण्डवाः, सूर्यचन्द्रादयः, इन्द्ररुद्रादयः, तपस्विनः चापि मयि एव सन्ति इति।
अपरक्षणे जनेषु पश्यत्सु एव कृष्णस्य हृदयभागतः तेजोमय्यः अग्निज्वालाः निर्गताः। तस्य ललाटे बुद्धः, बाहौ एकादश रुद्राः, भुजयोः दिक्पालकाः, मुखे अग्निः च सर्वैः दृष्टाः। एतत् अपूर्वं दृश्यं दृष्ट्वा सर्वे दिग्भ्रान्ताः। अग्रे किमपि द्रष्टुम् अशक्नुवन्तः ते नेत्रे निमीलितवन्तः। श्रीकृष्णः द्रोणाय, भीष्माय, विदुराय, सञ्जयाय च दिव्यदृष्टिम् अनुगृहीतवान्। तेन ते कृष्णस्य विश्वरूपं द्रष्टुं शक्तवन्तः। किं कर्तव्यतामूढः धृतराष्ट्रः वास्तुस्थितिं ज्ञातुम् अशक्नुवन् अपृच्छत्, किम् एतत् प्रवर्तते अत्र इति। श्रीकृष्णः धृतराष्ट्रम् अपि दिव्यदृष्टिदानेन अनुगृहीतवान्। अनुवर्तते